ॐ नमो भगवते वासुदेवाय। अथ द्वितीयोऽध्यायः। नारद उवाच। वृथा खेदयसे बाले अहो चिन्तातुरा कथं। श्रीकृष्णचरणाम्भोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात्। पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका। त्वया हूतस्तु भगवान् याति नीचगृहेष्वपि। सत्यादित्रियुगे बोध वैराग्यौ मुक्तिसाधकौ। कलौ तु केवला भक्तिर्ब्रह्मसायुज्यकारिणी। इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः। परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा। त्वां तदाज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूधरिस्तदा। मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च। भूमौ भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गता भुवि। कृतादिद्वापरस्यान्तं महानन्देन संस्थिता। कलौ मुक्तिः क्षयं प्राप्ता पाखण्डामयपीडिता। त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च। पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव। तथापि चिन्तां मुञ्चत्वमुपायं चिन्तयाम्यहम्। कलिना सदृशः कोऽपि युगो नास्ति वरानने। तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मांस्तिरस्कृत्य पुरस्कृत्य महोत्सवान्। तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह। पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी। न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा। भक्तियुक्तमनस्कानां स्पर्शने न प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा। हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते। कलौ भक्तिः कलौ भक्तिर्भक्त्या कृष्णः पुरः स्थितः। भक्तिद्रोहकरा ये च ते सीदन्ति जगत्त्रये। दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः। अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः। अलं ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा। सूत उवाच। इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा। सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच। अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला। न कदाचिद्विमुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मद्बाधा ध्वंसिता क्षणात्। पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। सूत उवाच। तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः। तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखं संयोज्य करणान्ते शब्दमुच्चैः समुच्चरन्। ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यताम्। वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चिच्चोत्थितौ बलात्। नेत्रैरनवलोकन्तौ जृम्भन्तौ सालसावुभौ भगवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ। क्षुत्क्षामौ तौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च। अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निति गोविन्दं स्मारयामास भार्गव। व्योमवाणी तदैवाभून्मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः। एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर तत्ते कर्माभिधास्यन्ति साधवः साधुभूषणाः। सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयोः गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति। इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं। नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन्। नारद उवाच अनयाकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयोः। क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया। सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन् मार्गे मुनीश्वरान्। वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्गेयमिति चापरे। मूकीभूतास्तथान्ये तु कियन्तस्तु पलायिताः। हाहाकारो महानासीत् त्रैलोक्ये विस्मयावहः। वेदवेदान्तघोषैश्च गीतापाठैर्विबोधितं। भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा उपायो नापरोऽस्तीति कर्णे कर्णे जपञ्जनाः। योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानुषैः। एवं ऋषिगणैः पृष्टैर्निर्णीयोक्तं दुरासदं। ततश्चिन्तातुरः सोऽथ बदरीवनमागतः। तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः। तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिसत्तमः। नारद उवाच इदानीं भूरि भाग्येन भवद्भिः सङ्गमो भवत्। कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि। भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः। पञ्चहायनसंयुक्ताः पूर्वेषामपि पूर्वजाः। सदा वैकुण्ठनिलया हरिकीर्तनतत्पराः। लीलामृतरसोन्मत्ताः कथामात्रैकजीविनः। हरिः शरणमेवं हि नित्यं येषां मुखे वचः। अतः कालसमादिष्टा जरायुष्मान्न बाधते। येषां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा। भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ। अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरैः। अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरम्। भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः। कुमारा ऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि। अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानामग्रणीर्योगभास्करः। त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनी घटते कृष्णदासस्य भक्तेः संस्थापना सदा। ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः। वैकुण्ठसाधकः पन्थाः स तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते। सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तदुच्यते शृणुष्वाद्य स्थिरचित्तः प्रसन्नधीः। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचकाः। सत्कर्मसूचको नूनं ज्ञानयज्ञः स्मृतो बुधैः श्रीमद्भागवतालापः स तु गीतः सुखादिभिः। भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयोः कष्टं सुखं भक्तेर्भविष्यति। प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनिः कलेर्दोषा इमे सर्वे सिंहशब्दाद्वृका इव। ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति। नारद उवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां नोदतिष्ठत्रिकं यदा। श्रीमद्भागवतालापात् तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे। छिन्दन्तु संशयं ह्येनं भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सलाः। कुमारा ऊचुः वेदोपनिषदां साराज्जाता भागवती कथा अत्युत्तमा ततो भाति पृथग्भूता फलाकृतिः। आमूलाग्रं रसस्तिष्ठन्नास्ते न स्वाद्यते यथा स भूयः सम्पृथग्भूतः फले विश्वमनोहरः। यथा दुग्धे स्थितं सर्पिर्न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम्। इक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सामिष्टा तथा भागवती कथा। इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं। वेदान्तवेदसुस्नाते गीताया अपि कर्तरि परितापवति व्यासे मुह्यत्यज्ञानसागरे। तदा त्वया पुरा प्रोक्तं चतुःश्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः। तत्र ते विस्मयः केन यतः प्रश्नकरो भवान्। श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनम्। नारद उवाच। यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्दितानां। निःशेषशेषमुखगीतकथैकपानाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि। भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै। अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि तदुदयते विवेकः। ॐ इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।